ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरतिवन्तोष्टुयमानोऽप्यगुणो विभ्रविजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उत्तरकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 17 पाठः गतपाठः प्रवृत्तः। अस्मिन् 17 पाठे तत्र सर्वादौ अस्माभिः सूत्रं पठितं। वस्तुतः वार्तिकम् आदौ पठितं। भाषायां शासि युधि दृशि धृषि मृषिभ्यो युज्वाच्यः इति। अत्र लौकिके प्रयोगे गम्यमाने नाम भाषा नाम लोकः। तत्र शासि इत्यादयः धातवः ये अत्र परिगणिताः सन्ति तेभ्यः धातुभ्यः तत्र युच् इति प्रत्ययः वक्तव्यः। तत्र दुःशासनः, दुर्योधनः इत्यादीनि उदाहरणानि तत्र साधितानि। ग्रन्थे वार्तिकसम्बद्धानि अनुक्तान्यपि उदाहरणानि दुर्दर्शनः, दुर्धर्षणः, दुर्मर्षणः इत्यादीनि अस्माभिः विचारितानि। ततः अनन्तरं तत्र णत्वनिषेधविधायकं सूत्रम् अस्माभिः पठितं। षात् पदान्तात् इति। पदान्ते पदे अन्तः इति तत्र विग्रहः कृतः। पदे परतः अन्ते यः षकारः वर्तते तस्य षकारस्य नस्य णत्वं न भवति। निष्पानं, सर्पिष्पानम् इति उदाहरणद्वयं दृष्टम्। ततः षात् किं निर्णयः इति प्रत्युदाहरणं दृष्टम्। अत्र षकारात् परतः नकारः न भवति इति कृत्वा णत्वमपि न भवति। पदान्तात् किं पुष्णाति, अत्र पदान्तात् षकारात् परतः नास्ति इति कृत्वा तत्र णत्वं भवत्येव, निषेधः न प्रवर्तते इति भावः। निर्णयः इत्यत्र णत्वनिषेधः न प्रवर्तते, णत्वं तु भवत्येव इति भावः। अस्तु, ततः पदे अन्तः पदान्तः इति सप्तमी समासोऽयं तेनेहन सुसर्पिष्केण इति तत्र विशेषेण प्रत्युदाहरणान्तरञ्च पठितम्। ततः अग्रे सूत्रं पठितम्। आवश्यका धमर्ण्ययोर्णिनिः। एतावता तत्र खलर्थाः सम्पन्नाः। तत्र आवश्यके आधमर्ण्ये च, आधमर्ण्ययुक्ते च कर्तरिवाचके कर्तरिवाच्ये धातोः णिनि प्रत्ययः भवति। अवश्यङ्कारी, शतन्दायी इति णिनि प्रत्ययान्ततया उदाहरणद्वयम् अस्माभिः दृष्टम्। ततः अग्रे सूत्रं पठितं। कृत्याश्च आवश्यकाधमर्ण्ययोरित्येव, अनयोः अर्थयोः कृत्यप्रत्ययाः अपि भवन्ति। भावे कर्मणि च तयोरेव कृत्यक्तखलर्थाः इति पठितं खलु। ततः भावकर्मणोः नाम तत्र भावकर्मणोः इति अनुवर्तते। अवश्यं हरिः सेव्यः इति आवश्यकार्थे कृत्यप्रत्ययस्य उदाहरणं दृष्टं। शतं देयम् इति च आधमर्ण्यार्थे कृत्यप्रत्ययस्य देयम् इति उदाहरणं दृष्टम्। ततः तिच्क्तौ च संज्ञायाम् इति अग्रिमं सूत्रं पठितम्। धातोः तिच्क्तश्च स्यात् आशिषि संज्ञायाम् इति अर्थः दृष्टः सूत्रस्य। तितुत्रा तथा सिसुसर्गसेषु च इति नेट्
भवताद्भूतिः इति रूपं साधितं तिप्रत्ययपरतः प्राप्यमाणः इडागमः अत्र निषेधं प्राप्तः। ततः दीर्घविधानविधायकम् अनुनासिकलोपविधायकं च अग्रिमं सूत्रम् अस्माभिः पठितं न क्तिचिदीर्घश्च इति। तत्र सूत्रस्य अर्थः दृष्टः। षष्ठमिदं सूत्रम् अनिटां वनति तनोत्यादीनां च दीर्घानुनासिकलोपौ न स्तः क्तिचि परे इति सूत्रस्य अस्य अर्थः दृष्टः। ततः यन्तिः रन्तिः वन्तिः तन्तिः अत्र सर्वत्रापि तत्र अनुदात्तोपदेशवनतितनोत्यादीनाम् अनुनासिकलोपो झलिङ् इत्यनेन यः मकारस्य लोपः प्राप्तः किञ्च नक्तिचिदीर्घश्च इत्यनेन तत्र निषेधः कृतः। किञ्च अनुनासिकस्य कुज्झलोपः इत्यनेन यः दीर्घः प्राप्तः सोऽपि निषेधं गतः। अतः यन्तिः रन्तिः वन्तिः तन्तिः इत्यादीनि उदाहरणानि तत्र साधितानि। ततः अग्रे सूत्रं पठितं सनः क्तिचिलोपश्चास्यान्यतरस्याम् इति। सूत्रस्य अर्थः दृष्टः। सनोतेः क्तिचि आत्वं वा स्याल्लोपश्च वा नाम आत्वं लोपः एतदुभयं विकल्पेन भवति इत्युक्तम्। ततः सनुतात् नाम आशीर्लिङ्गि तद् एकम् उदाहृत्य प्रदर्शितं नाम अर्थपरतया इदं पदं लोटि उदाहृत्य प्रदर्शितं यद् एतत् सूत्रस्य तन्नोदाहरणं। तथा सातिः सतिः सन्तिः एते अत्र विकल्पपूर्वकतया त्रयः प्रयोगाः अथवा त्रीणि उदाहरणानि इमानि अस्माभिः दृष्टानि। ततः क्तान्तं संज्ञायां गम्यमानायाम् उदाहृतं देवाः एनन्देयासुः देवदत्तः इति विशेषणरूपं साधितम्। तदनन्तरम् अलङ्खल्वोः प्रतिषेधयोः प्राचाङ्क्त्वा इति अग्रिमं सूत्रम् अस्माभिः पठितुम् आरब्धम्। अस्य सूत्रस्य अर्थः दृष्टः। अर्थविषयिणी चर्चा क्रियमाणा वर्तते। मम पुस्तके नाम मोतिलाल् बनारसिदासतः यत् पुस्तकम् अस्ति तस्मिन् पुस्तके यः पाठः भ्रष्टः वर्तते तस्य च पाठस्य अत्र सङ्गतिः अपि प्रदर्शिता। नाम लुप्तः तत्र कश्चन पाठः यः वर्तते सः पाठः तत्र प्रदर्शितः। नाम वस्तुतः तत्र सूत्रार्थः यथा कौमुद्यां वर्तते स च एवं भवति। प्रतिषेधार्थयोः अलङ्खल्वोः उपपदयोः क्त्वा स्यात् इति अर्थः दृष्टः। आम् तर्हि अत्रत्यं पाठं सम्यक् कृत्वा यदि भवतां पुस्तकेषु सम्यक् अस्ति तर्हि तु सम्यक् यदि नास्ति तर्हि तु अत्रत्यं पाठं सम्यक् कृत्वा ततः परम् अधुना वयम् अग्रे पठिष्यामः। अस्मिन् सूत्रे विचारः इतोपि करणीयः वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। सकृत् पठामः ततः अग्रे प्रविशामः। आत्वमिति विड्वनोरनुनासिकः स्यात् इत्यतस्तदनुवृत्तेरिति भावः। लोपश्चेति अन्त्यस्य नकारस्येति शेषः। क्ते उदाहरिष्यन्नाह देवा एनन्देयासुरिति आशीर्लिङ् देवदत्त इति तयोरेवेति कर्मणि क्तः क्तिचा बाधः मा भूदिति क्तविधिः अन्यथा अपवादेन क्तिचा क्तो बाध्येत वासरूपविधिस्तु स्त्रियाङ्क्तिन् इत्यतः प्रागेवेति प्रैषादिसर्ग इति सूत्रे भाष्ये स्पष्टम्।
अलङ्खल्वोः उक्त्वा स्यादिति भावार्थकोऽयम् अव्ययकृतो भावे इति वचनात् एतच्च तुमर्थे शेषेण इति सूत्रे भाष्ये स्पष्टम् इति। एतावत्पर्यन्तञ्च व्याख्याभागं वयं गते पाठे पठितवन्तः। अधुना वयम् अत्र अग्रिमस्य पाठस्य आरम्भं कुर्मः। एतावता गतः पाठः 17 पाठः अस्य उत्तरकृदन्तप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् अस्य उत्तरकृदन्तप्रकरणस्य अस्माकं क्रमे 18 पाठः तत्र आरब्धः भवति। तत्र किं कथयति व्याख्याता अग्रे सूत्रस्य अर्थकरणपरतया तत् पश्यामः। आम्, ननु उदीचां माङो व्यतिहारे इत्युत्तरसूत्रे, इतः परतः यत् सूत्रं वर्तते, उदीचाङ्ग्रहणात् अस्य नित्यत्व आवश्यकत्वात् प्राचाङ्ग्रहणं व्यर्थम् खलु इत्यत आह। प्राचाङ्ग्रहणं पूजार्थं नाम पङ्क्तेः अभिप्रायः वक्तः खलु। नाम इतः अग्रे यत् सूत्रं वर्तते तत्र उदीचामिति ग्रहणं कृतं वर्तते खलु। तर्हि उदीचामाचार्याणां मते तत्र उदीचां माङो व्यतिहारे नाम माङः व्यतिहारे उदीचाम् आचार्याणां मते क्त्वा भवति। तत्र व्यतिहारार्थे माङः क्त्वा स्यात् इति तस्य अर्थः पठनीयः अस्ति अचिरेण। तर्हि तत् उदीचामाचार्याणां मते खलु। तर्हि अत्र तु नित्यतया भवेत् वा न वा? तर्हि तत्र औदीच्यानां ग्रहणसामर्थ्यात् प्रकृतसूत्रे नित्यतया क्त्वा स्यात्। तर्हि तदर्थं पुनः प्राचाम् इति ग्रहणं किमर्थं कर्तव्यं? व्यर्थं खलु। प्राचाङ्ग्रहणेन पुनः अत्र विकल्पः उत्पन्नः स्यात्। अतः तदर्थमुच्यते प्राचाङ्ग्रहणं पूजार्थं मूले उच्यते खलु। तदेव यः पाठः लुप्तः अस्ति सः लुप्तः पाठः यः गतकक्षायां लेखितः तं पाठं पुरस्कृत्य चिन्तयन्तु। सम्यक्। न प्राचामिति ग्रहणं तु पूजार्थं सम्माननार्थं वर्तते इति भावः। अतः तेन अत्र विकल्पः उत्पन्नः भवति इति नास्ति। अग्रे कथयति न च वासरूपविधिराशङ्क्यः। कुतः? तस्य स्त्रियाङ्क्तिनिति इत्यतः प्रागेव प्रवृत्तेरुक्तत्वात्। स्त्रियाङ्क्तिन् इत्यतः पूर्वमेव तर्हि स्त्र्यधिकारात् ऊर्ध्वमपि स्त्र्यधिकारात् उपरिष्टादपि अथवा स्त्र्यधिकारानन्तरं यानि सूत्राणि वर्तन्ते यत्र स्त्रियाम् इति विषयः न सम्बध्यते तत्रापि वासरूपविधेः प्रवृत्तिर्नास्ति इति ह्यः अपि व्याख्यायां पठितमस्माभिः। अधुना पुनः एतेन स्मार्यमाणं वर्तते। अतः अयं विषयः सर्वदा स्मर्तव्यः। स्त्रियाम् इत्यतः पूर्वमेव वासरूपविधिः प्रवर्तते। स्त्रियाम् इत्यतः अनन्तरं स्त्रियाम् इति नाम स्त्रियाङ्क्तिन् इत्यत्र स्त्रियाम् इत्यस्य अधिकारस्य समापनानन्तरमपि ततः पूर्वमपि नाम स्त्रियाङ्क्तिन् इत्यतः स्त्रियाम् इति अधिकारः कृत्सु यत्र आरब्धः ततः आरभ्य तदधिकारसमाप्तेः परमपि तत्र वासरूपविधेः प्रवृत्तिर्नास्ति। आम्, कदाचित् स्त्रियाङ्क्तिन् इति स्त्र्यधिकारात् पूर्वं किञ्चन सूत्रं परतः च नाम स्त्रियां विद्यमानं किञ्चन च सूत्रं तत्र चेत् वासरूपविधिर्भवत्येव इति अस्माभिः पूर्वं पठितं वर्तते। अस्तु, अग्रे कथयति अलन् रोदनेन इत्यादि तु बहुलग्रहणात् समाधेयम् इत्यलम्। इत्यादि तु तत्र अलन् रोदनेन नाम रुदित्वा इति कथम् अलन् रुदित्वा इति भवेत् खलु।
अतः अलं रोदनेन इति तत्र कथं तृतीया दृश्यते इति चेत् बहुलग्रहणात् समाधेयं, परन्तु अलं रोदनेन इत्यत्र अस्माभिः अलं श्रमेण इत्यादिषु तत्र तृतीया हेतौ तृतीया भवति इति तत्र पठितं वर्तते खलु। नाम तत्र क्त्वा इति प्रत्ययस्य अभावः बहुलग्रहणात् द्रष्टव्यः इति भावः इति कथयति। एवं खलु। आम्, तर्हि अग्रे पश्यामः। इतोपि एतावता उदाहरणं न दृष्टमस्ति प्रकृते अस्माभिः। कथयति व्याख्याता उपपदसमासे लोपमाशङ्क्याः, क्षन्तव्यम्, उपपदसमासे ल्यपमाशङ्क्याः अमैवाव्ययेन इति अस्ति। मूले पङ्क्तिः द्रष्टव्या किमस्ति? अमैवाव्ययेन इति नियमान्नोपपदसमासः। नाम उपपदमत्र गृह्यते, अलम् इति खलु इति उपपदभूतं पदद्वयमत्र गृह्यते, तथापि अत्र समासः नास्ति इति भावः। तर्हि अमैवाव्ययेन इति नियमात् नोपपदसमासः, नाम एतत् कः अयं नियमः, सः नियमः ज्ञातव्यः। ततः अत्र कुतः उपपदसमासो न भवति इत्येतस्य विषयस्यापि स्पष्टता स्यात्। अमैवाव्ययेन इति सूत्रमस्माभिः पूर्वं पठितमासीत्, भवन्तः स्मरेयुः। समासप्रपञ्चने तत्र उक्तम् अमैव तुल्यविधानं यदुपपदं तदेव अव्ययेन सह समस्यते, नान्यत् किमपि, यथा स्वादुङ्कारम् इति तत्र पठितम्। ततः तत्र उक्तं नेह कालसमयवेलासु तुमुन् कालः समयो वा वेला भोक्तुम् अमैव इति किम् अग्रे भोजम् अग्रे भुक्त्वा विभाषाग्रे प्रथमपूर्वेषु उक्त्वा अणुमुलौ अमा च अन्येन तुल्यविधानम् एतत् इति। तत्र अम् इति च अणुमुल् इति प्रत्ययः विवक्षितः, अणुमुलः अम् इति तत्र अवशिष्यते। अतः अयन्तु क्त्वा प्रत्ययः यः अस्ति सः अमा अर्थात् अणमुला तुल्यविधानः नास्ति, अयं क्त्वा प्रत्ययः। अतः प्रकृते समासः न भवति इति अमैवाव्ययेन इत्यत्र अपि अस्माभिः कश्चन विषयः श्रुतः। किञ्च सः अणमुल् प्रत्ययः यथा विधीयते, येन विधीयते, तत्तु अत्रैव अस्माभिः अग्रे पठिष्यते प्रकरणे भवतु। एवं तर्हि प्रकृते तन्नियमात् अमैवाव्ययेन इति नियमकारणात् प्रकृते समासः न भवति इति अत्र विशेषः अस्ति। ततः अस्तु इति तत्र समासशङ्का वारिता। अधुना तत्र उदाहरणं किं भवति इति द्रष्टव्यं वर्तते। तत्र अलन्दत्वेति इत्यस्ति। ततः पूर्वमुक्तवान् दोदद्घोः इत्यनेन दत् दत् दद् इति वा आदेशः भवति। थान्तत्वं वा दान्तत्वं वा तान्तत्वं वा कथञ्चिदपि स्वीकुर्मः चेत् अपेक्षितानि रूपाणि लभ्यन्ते एव इति तिङन्तप्रपञ्चने दोदद्घोः इति सूत्रपठनवेलायाम् अस्माभिः ज्ञातमासीत्। अस्तु, तर्हि अलङ्खल्वोः अत्र प्रतिषेधार्थत्वम् अपेक्षितम्। अतः अलं दत्त्वा इति अलमिति उपपदे दा धातोः क्त्वा प्रत्यये सति दद्भावे च सति दत्त्वा इति रूपं यत् सिद्ध्यति तस्य कोऽर्थः तत् कथयति व्याख्याता। दानेन किञ्चिदपि साध्यन्नास्ति इत्यर्थः। वा न वा? अतः दानेन न किमपि सेत्स्यति इति भावः। प्रतिषेधः अस्ति, दानं मास्तु इति भावः खलु। तत्र आम् व्याख्यातः ईत्वं स्मारयति, गुमास्थेति मूले उक्तं खलु किम्
गुमास्था स्मारणमेव तावदेव। क्व पीत्वा खलु खलु व्याख्या पानेन साध्यं नास्ति इत्यर्थः। पीत्वा खलु अत्र प्रतिषेधार्थे खलु अस्ति, न तु निश्चयात्यर्थे इति विशेषः। ततः आम् अग्रे प्रत्युदाहरणविचारः अस्ति। दलकृत्यम् अलङ्खल्वोः किम् मा कार्षीत् अत्र सर्वम् अस्ति। निषेधवाचकत्वमपि अस्य प्रतिषेधवाचकत्वं माङः अस्ति। तथापि अत्र कृधातोः क्त्वा प्रत्ययः न भवति, यतः अलम् अथवा खलु इति एतद्वयमत्र नास्ति। सम्यक्। अतः कृधातोः अत्र नुङः एव प्रवृत्तिः भवति। नमाङ्योगे इति विधानात् नाम निषेधविधानात् अडागमस्तु न भवति इति विशेषः। अलङ्कारः इति प्रतिषेधयोः किं ततः पूर्वं पृच्छति किं प्रतिषेधयोः किम् अलङ्कारः। अत्र अलङ्करणार्थे नाम भूषणार्थे अलम् अत्र वर्तते, न तु प्रतिषेधार्थकः अयम् अलम् इति शब्दः अत्र वर्तते। अतः कृधातोः अत्र घञि सति तत्र अलङ्कारः इति रूपं सिद्धं भवति। अन्यथा अलङ्कृत्वा इति अनिष्टं रूपं भवति स्म इति विशेषः एतत् सूत्रगतः भवति। क्त्वा इत्यस्य एव प्रपञ्चने स्मः। तत्र साक्षात् अव्यवहितम् अग्रिमं सूत्रमधुना पठनीयम् अस्ति। सूत्रं भवति उदीचां माङो व्यतीहारे। व्याख्याता इङ्गितं करोति उदीचां माङो, मूले पश्यामः चेत् उदीचां माङो व्यतीहारे खलु। अत्रापि कश्चन पाठः भ्रष्टः अस्ति। व्यतिहार इति जातमस्ति। एकारः रेफात् परतः स्थापनीयः। उदीचां माङो व्यतीहारे इति सप्तम्यन्तं तत्पदम्। उदीचाम् इति षष्ठ्यन्तं, माङः इति प्रथमान्तं, व्यतीहारे इति सप्तम्यन्तं भवति। अलङ्खल्वोः प्रतिषेधयोः प्राजाङ्क्त्वा इति सूत्रात् क्त्वा इति अनुवर्तते। धातोः प्रत्ययः परश्च इति च अनुवर्तते। तत्र व्याख्याता कथयति व्यतिहारः विनिमयः। असकृत् पठितः अस्ति बहुषु सूत्रेषु व्यतिहारशब्दः। व्यतिहारः विनिमयः। समानकर्तृकयोः पूर्वकाले इत्यनेन सिद्धिम् आशङ्क्याः सूत्रमग्रे पठिष्यते। समानकर्तृकयोः पूर्वकाले, समानकर्तृकयोः धात्वर्थयोः पूर्वकाले विद्यमानात् धातोः क्त्वा स्यात् इति अग्रे पठिष्यते। तेनैव सिद्धिमाशङ्क्य उच्यते किम् अपूर्वकालार्थमिति मूले द्रष्टव्यम्। आदौ सूत्रार्थः मूले उक्तः अस्ति, तम् आदौ पठामः। व्यतिहारे अर्थे माङः क्त्वा स्यात्। माङ् धातोः क्त्वा इति प्रत्ययः भवति। अपूर्वकालार्थमिदम् इत्यस्ति। तत्र अपमित्य याचते, अपमाय याचते इति लक्ष्यं साधनीयं वर्तते। परन्तु अपमाय इत्यत्र इकारः न श्रूयते, अपमित्य इत्यत्र इकारः श्रूयते। अतः तस्य इकारविधानस्य विकल्पः अधुना अग्रे पठनीयः वर्तते। सूत्रस्य प्रयोजनं तु अस्माभिः दृष्टमेव। अपूर्वकालार्थमिदम् इति यदुक्तं तत् सम्यक्। ततः तत्र
षष्ठं सूत्रमग्रिमं पठनीयमस्ति, तच्च भवति एवं मयते हृदन्यतरस्याम् इति अस्ति। तत्र मयतेः इति षष्ठ्यन्तं भवति। इत् इति प्रथमान्तं भवति, अन्यतरस्याम् इति च विभक्तिप्रतिरूपकम् अव्ययं भवति। सम्यक्। व्याख्याता कथयति वान्यस्य संयोगादेः इत्यतः वेति अर्थात् वा इति न ल्यपि इत्यतः न ल्यपि इति चानुवर्तते इति भावः। सूत्रार्थः द्रष्टव्यः। मेङः इकारान्तादेशः स्यात् वा ल्यपि, एवं खलु। तर्हि प्रकृते मयतेः इत्यनेन तु मेङः इति ग्रहणं कृतं। ततश्च उदीयां माङो व्यतिहारे इत्यत्र च माङः परतः तत्र क्त्वा प्रत्ययः व्यतिहारे गम्यमाने कृतः वर्तते। तर्हि गतसूत्रे तु माङ्, अत्र मेङ्। तर्हि प्रकृते मेङ माङः अपि ग्रहणं भवति वा इति जिज्ञासा जायते। वस्तुस्तु गतसूत्रेपि तत्र मेङः एव निर्देशः वर्तते, नाम कृतात्वस्य निर्देशः वर्तते तत्र माङः इति। एवं खलु। यद्यपि धातुपाठे तु धातु उभयमपि धातुं वयं द्रष्टुं शक्नुमः। माङ् माने अपि च मेङ् प्रणिधाने, परन्तु एतेन तत्र मयतेर्दन्यतरस्याम् इत्यनेन इत्विकल्पः यदुच्यमानः अस्ति तेन भाति यत् मेङ् इत्यत्र गतसूत्रे उदीजाङ्माङो व्यतिहारे इति कौमुद्यां गतसूत्रे मे इति माङ् इति मेङ् इत्येतस्य एकारस्य आत्वस्य निर्देशं कृत्वा धातुः पठितः अस्ति इति भाति। तथैव द्रष्टव्यम्। आदेच उपदेशेषिति इत्यनेन इति चिन्तयामः। अस्तु, तर्हि तत्र उदाह्रियते अपमित्य याचते। तत्र अप इति उपसर्गपूर्वकात् मा धातो मे धातोः क्त्वा उदीजां मां व्यतिहारे इत्यनेन व्यतिहारार्थे गम्यमाने। ततः वस्तुतः ततः अपि पूर्वम् आदेच उपदेशेन आत्वं ततः क्त्वा ततः आकारस्य इत्वं मेङः इकारान्तादेशः। तर्हि इत्वे सति अपमि क्त्वा समासेन पूर्वे क्तोल्यपित्यनेन सूत्रेण क्त्वा स्थाने ल्यवादेशः अपमि य ह्रस्वस्य पितृकृतुकित्यनेन त्वगागमे सति अपमित्य इति सिद्ध्यति। इत्वाभावपक्षे तु अपमाय तत्र ह्रस्वाभावात् त्वप्रत्ययोऽपि न भवति इति भावः। तदेव व्याख्याता कथयति न ल्यपि इति अनुवर्तते इत्युक्तं खलु। न ल्यपि इत्यतः वस्तुतः ल्यपि इति अनुवर्तते, न इति तु नानुवर्तते खलु। मेङः इकारान्तादेशः स्याद् वा ल्यपि, तर्हि ल्यपादौ आनयः, ततः परम् अस्य इत्वस्य विकल्पः अवगन्तव्यः। अपमित्य याचते व्याख्याता कथयति त्वया गौर्दत्ता चेत् मया महिषः दीयते इत्येवं विनिमयं कर्तुं गां याचते इत्यर्थः। विनिमयविशेषे सति नाम तत्र व्यतिहारविशेषः वर्तते। इह विनिमयस्य पूर्वकारिकत्वाभावात् समानकर्तृकयोः नाम समानकर्तृकयोः पूर्वकाले इति न प्राप्तिः, नाम तेन क्त्वा प्रत्ययः न प्राप्यते। प्रत्युत याचनायाः एव पूर्वकालिकत्वात् याचेः क्त्वा प्राप्तिः। गतिसमासे क्तो ल्यप इत्वं तुकु। सम्यक्। अपमाय इत्वाभावे रूपम् ईद्यति इति ईत्वं तु न ल्यपि इति निषेधात्। सम्यक्। इति विशेषः अत्र द्रष्टव्यः। ततः अग्रे पश्यामः।
उदीचाङ्ग्रहणादिति मूले पश्यन्तु उदीचाङ्ग्रहणात् यथा प्राप्तमपि कथयति व्याख्याता तेन मेङः क्त्वाप्रत्ययस्य विकल्पाभावात् तदभावे याचेः पूर्वकालिकक्रियावृत्तित्वात् समानकर्तृकयोः इति क्त्वेति भावः याचित्वा अपयमते। अतः यथा प्राप्तं नाम समानकर्तृकयोः पूर्वक्रियावृत्तित्वात् समानकर्तृकयोः पूर्वकाले इत्यनेन क्त्वा प्रत्ययः सिद्ध्यति इति। एवं खलु उदीचां मते इदम् इति भावः। क्व उदीचां माङो व्यतिहारे इत्यत्र इति भावः। एवं खलु क्त्वाप्रत्ययस्य तर्हि तत्र विकल्पः न भवति। तदेव उक्तवान् खलु मेङः क्त्वाप्रत्ययस्य विकल्पाभावः तदभावे याचेः पूर्वकालक्रियावृत्तित्वात् समानकर्तृकयोः इति क्त्वेति भावः। न क्त्वाप्रत्ययः एव परन्तु भिन्नसूत्रेण इत्युच्यते। एवं खलु इति कश्चन सूक्ष्मः भेदः अत्र दलकृत्ये उक्तः वर्तते। नाम उदीचाङ्ग्रहणप्रयोजनपरतया उक्तः वर्तते अयं भेदः। सम्यक् अस्तु। ततः अग्रिमं सूत्रमधुना वयं पठामः। मूले व्याख्यायां च सूत्रं भवति अग्रिमं क्त्वाप्रत्ययविधायकं परावरयोगे च इति। तत्र क्त्वाप्रत्ययविधायकं तृतीयम् इदं सूत्रं वयं पठन्तः स्मः। अलङ्खल्वोः प्रतिषेधयोः प्राचाङ्क्त्वा उदीयां माङो व्यतिहारे अपि च परावरयोगे च इति अधुना। अत्र परावरयोगे इति सप्तम्यन्तं सप्तमी विभक्तेः एकवचनान्तं भवति। च इति तु अव्ययपदं भवति। परञ्च अवरञ्च परावरे तयोः योगः परावरयोगः। तस्मिन् परावरयोगे द्वन्द्व नाम तत्र इतरेतरयोगद्वन्द्वगर्भषष्ठी तत्पुरुषसमासः भवति। अलङ्खल्वोः प्रतिषेधयोः प्राचाङ्क्त्वा इत्यतः क्त्वा इत्येन वर्तते। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। व्याख्याता कथयति परावरयोर्योगे इति विग्रहः स च विग्रहः अस्माभिः कृत एव। ततः कथयति परयोगे अवरयोगे च क्त्वेति लभ्यते। अस्तु परेण कस्य योगः इति आकाङ्क्षायाम् अवरस्य इति लभ्यते। अवरेण कस्य योगः इति आकाङ्क्षायां परस्य इति लभ्यते। तद् उदाहरणे इतोपि स्फुटीभविष्यति। तदाह परेण पूर्वस्य मूले सूत्रार्थं पश्यामः। परेण पूर्वस्य अवरेण परस्य योगे गम्ये धातोः क्त्वा स्यात्। तत्र उदाह्रियते। ततः पूर्वं व्याख्याता कथयति अवरस्य इत्यर्थः परावरशब्दौ हि क्रमात् व्यवहित अव्यवहितदेशवृत्तिवाचिनौ एवं। नाम साक्षात् परशब्दः अथवा अपरशब्दः इति नापेक्षितः। क्त्वा स्यादिति अव्ययकृतो भावे इति वचनात् अयमपि भावार्थक एव अवरस्य परयोगे उदाहरति अप्राप्य नदीं पर्वत इति। एवं खलु अप्राप्य नदीं पर्वतः नाम नदेः प्राप्तितः पूर्वमेव पर्वतः वर्तते इति भावः। एवं खलु परभागे या स्थिता नदी वर्तते ततः पूर्वं पर्वतः वर्तते इति भावः। तद् व्याख्याता कथयति पश्यन्तु। क्षिणदेशे निवसतः क्षिणदेशे वा दक्षिणदेशे वा दक्षिण इति स्यात् खलु दक्षिणदेशे निवसतः विन्ध्यं
गङ्गाञ्च नदीम् अधिकृत्य प्रवृत्तमिदं वाक्यम्। विन्ध्यस्योत्तरत एव हि गङ्गा तथा च दक्षिणदेशस्थाना गङ्गोत्तरेण विना विन्ध्यपर्वतः प्राप्यत्वेन स्थितः इत्यर्थः। विन्ध्यस्य दक्षिणतः गङ्गायाः अभावात् इति भावः। तथा च दक्षिणदेशस्थानां विन्ध्यव्यवहिता गङ्गा देशीयापेक्षया व्यवहितस्य विन्ध्यस्य दाक्षिणात्यापेक्षया व्यवहिततया गङ्गया योगः गम्यते इति विस्तरेण कथयन् अस्ति। अर्थः तु स एव, नाम तत्र परभागे या स्थिता नदी वर्तते ततः पूर्वं पर्वतः वर्तते इति भावः। परनदीयोगोऽत्र नद्याः इत्युक्तं, तदेव व्याख्याता कथयति। तदाह परनदीयोगोऽत्र पर्वतस्य इति अस्ति। अथ अपरेण परस्य योगे उदाहरति। अतिक्रम्य पर्वतं स्थिता नदीति। अतिक्रम्य पर्वतं स्थिता नदी कथयति। अवरपर्वतयोगोऽत्र नद्याः कथयति। दाक्षिणात्यानाम् अव्यवहित विन्ध्यपर्वतातिक्रमेण एव व्यवहिता गङ्गा प्राप्यत्वेन स्थिता इत्यर्थः। अत्र अव्यवहितत्वेन विन्ध्येन दाक्षिणात्यापेक्षया व्यवहितायाः गङ्गायाः योगः गम्यते। तदाह अवरपर्वतयोगोऽत्र नद्याः इति। इह अप्राप्तेः अतिक्रमणस्य च विन्ध्यस्थितिपूर्वकालकत्वाभावात् समानकर्तृकयोः पूर्वकाले इत्यस्य न प्राप्तिः। सामान्यतया वक्तव्यं चेत् पर्वतस्य अतिक्रमणं विधाय नदी स्थिता वर्तते इति भावः। अतिक्रम्य पर्वतं स्थिता नदी। अतिक्रम्य अत्र क्त्वा अस्ति, क्त्वा स्थाने ल्यप् भवति। एवमेव गते उदाहरणे अपि अप्राप्य एवं खलु। प्र इति उपसर्गपूर्वकात् आपधातोः क्त्वा तस्य समासेन पूर्वयुक्तो लिपितेन ल्यप् भवति। अतिक्रम्य इत्यत्रापि अधिपूर्वकात् क्रमधातोः क्त्वा प्रत्ययः तस्य स्थाने ल्यप् भवति। अवरपर्वतः अत्र योगः नद्याः इत्युक्तम्। अवरः यः पर्वतः तेन सह योगः प्रकृते नद्याः वर्तते। अतः परयोगः अवरयोगः इति उभयतापि अत्र योगः द्रष्टव्यः भवति। समीचीनम् इति कश्चन विशेषः अत्र वर्तते। अग्रे सूत्रं भवति, व्याख्याता इङ्गितं करोति। समानकर्तृकयोः मूले पश्यामश्चेत् समानकर्तृकयोः पूर्वकाले इति दृश्यते तत्र सूत्रं सम्यक्। तत्र आम् पदच्छेदः द्रष्टव्यः। समानकर्तृकयोः इति तत्र षष्ठीविभक्तेः द्विवचनान्तं भवति। पूर्वकाले इति सप्तम्यन्तं भवति। विग्रहः द्रष्टव्यः। समानः कर्ता ययोः तौ समानकर्तृकौ। सम्यक् समासान्तः कप्रत्ययः भवति। पूर्वकाले खलु। पूर्वश्चासौ कालश्च पूर्वकालः। तस्मिन् पूर्वकाले इति अत्र विग्रहः द्रष्टव्यः। ततः सूत्रस्य अर्थः द्रष्टव्यः, परन्तु ततः पूर्वमत्र किम् अनुवर्तते तद्द्रष्टव्यम्। अनुवर्तनं तदेव एकस्यैव क्त्वा इत्येतस्य अलङ्खल्वोः प्रतिषेधयोः प्राचां त्वा इत्यतः त्वा इति अनुवर्तते। ततः सूत्रार्थः द्रष्टव्यः। व्याख्याता कथयति समानकर्तृकयोः इति निर्धारणे षष्ठी वर्तते। स्थानषष्ठी तु अत्र न शङ्क्या, निर्धारणषष्ठी एषा भवति। ततः कथयति पूर्वकाल इत्यस्य पूर्वकालके धात्वर्थे इत्यर्थः।
विद्यमानादिति शेषः त्वा स्यादिति मूलसूत्रार्थः द्रष्टव्यः। समानकर्तृकयोः धात्वर्थयोः पूर्वकाले विद्यमानात् धातोः त्वा स्यात् इति। सम्यक् व्याख्याता कथयति अव्ययकृत्वात् भावार्थकोऽयम् अयं त्वा प्रत्ययः अपि भावार्थकः भावे भवति इति भावः। भुक्त्वा व्रजति इत्यस्ति खलु। भुक्त्वा व्रजति अत्र पूर्वकालिकक्रिया वर्तते भोजनक्रिया, तदुत्तरकालिकक्रिया वर्तते व्रजनक्रिया। सम्यक् तत्र कथयति व्याख्याता पूर्वकालिकभोजनात् उत्तरकालिकं व्रजनमित्यर्थः। तर्हि पूर्वकालिकक्रियासम्बद्धः धातुः कः? भुज्। तस्मात् क्त्वा प्रत्ययः भवति। भुज् त्वा कित्वात् पुगन्तलघुपदगुणः न भवति। ततः प्रकृते तत्र नाम कुत्वं भवति खलु। चोः कुः इत्यनेन कुत्वे सति भुक्त्वा इति सिद्ध्यति। सम्यक् अग्रे पश्यामः। द्वित्वम् अतन्त्रम् खलु। नाम समानकर्तृकयोः इति द्वित्वम् अविवक्षितमिति भावः। द्वित्वं तत्र श्रूयते खलु। नाम तत्र पूर्वकालिकी काचित् क्रिया तदुत्तरकालिकी काचित् क्रिया इति क्रियाद्वयमेव अपेक्षितमिति नास्ति। बह्व्यः अपि क्रियाः भवितुम् अर्हन्ति। स्नात्वेति मूले पश्यन्तु। स्नात्वा भुक्त्वा पीत्वा व्रजति। स्नानं कृत्वा ततः भुक्त्वा ततः पीत्वा ततः व्रजति इति भावः। कथयति स्नात्वेति स्नानभोजनपानोत्तरकालिकं व्रजनमित्यर्थः। अत्र व्रजनापेक्षया स्नानादीनां बहूनां पूर्वकालिकत्वेपि क्त्वेति भावः। एतच्च भाष्ये स्पष्टम्। सम्यक् अग्रे कथयति पूर्वं भुङ्क्ते ततः व्रजति इत्यत्र तु पूर्वशब्देन एव पूर्वत्वस्य अवगमात् उक्तार्थानां प्रयोगः इति न्यायात् न क्त्वा। नाम अस्मिन् वाक्ये कस्मिन् वाक्ये पूर्वं भुङ्क्ते ततः व्रजति त्वा न भवति। अतः तथैव वाक्यं तत्र उच्यते। पूर्वं भुक्त्वा ततः व्रजति इत्यत्र तु न क्रिययोः पौर्वापर्यं किन्तु कर्त्रोरेव अन्येभ्यः भोक्तृभ्यः पूर्वं भुक्त्वा पश्चात् व्रजन्त्येभ्यः भोक्तृभ्यः इत्यर्थः इति प्रयोगान्तरस्य विश्लेषणमपि क्रियते। ततः अग्रे कथयति आस्यते भोक्तुम् इत्यत्र तु वासरूपविधिना लट् इति भाष्यादौ विस्तरः। नमधातोः क्त्वा आह अस्तु आस्यते भोक्तुम् इत्यत्र वासरूपविधिना लट् भवति परन्तु समानकर्तृकयोः पूर्वकाले इत्यत्रैव वा भोजनार्थम् उपविशति इति। तर्हि त्वा प्रत्ययान्ततया सङ्गतिः भवति वा इति द्रष्टव्यम्। अस्तु भाष्यस्थः अयं विचारः। अग्रे कथयति नमधातोः क्त्वा प्रत्यये आह किमाह अनुदात्तेति इति मूले अनुदात्त इति अनुनासिकलोपः। परन्तु उदाहरणं क्व अस्ति? सत्यं विष्णुं नत्वा स्तौति तत्र मूले अस्ति खलु उदाहरणम्। आम् किमिदं सूत्रम् इति चेत् अनुदात्तोपदेशवनतितनोत्यादीनाम् अनुनासिकलोपझलिङ् इति भवति इदं सूत्रम्। ततः व्याख्याता कथयति स्वरति सूति सूयति धूयिभ्यः त्वा प्रत्ययस्य शुकः इति निषेधं बाधित्वा
स्वरति सूति सूयति इति इड्विकल्पमाशङ्क्याः स्वरतेत्यादृति नैव तत्र विष्णुं नत्वा स्तौति इति उदाहरणस्थः विचारः तु सम्पन्नः एवं तर्हि क्षन्तव्यः अग्रिमस्य उदाहरणस्य विषये अधुना चर्चा अत्र आरब्धा वर्तते तर्हि नं त्वा मकारस्य लोपः नत्वा इति भवति अस्तु अग्रे स्वरत्येत्यादेरिति मूले स्वरत्यादेरिति मूले उक्तं खलु किमुक्तं स्वरत्यादेः श्युकः किति नियमम् इति नित्यम् इडभावं नित्यम् इडभावः इडभावनम् इटः अभावः पूर्वविप्रतिषेधेन व्याख्यातारम् इतोपि पश्यामः नाम एतत् श्रुत्वा स्मृत्वा सूत्वा धूत्वा इत्यादिषु प्रयोगेषु इदम् उच्यमानं वर्तते किं कथयति पुनः व्याख्यात्रा यतः चर्चा आरब्धा तां पश्यामः स्वरति सूति सूयति धूयिभ्यः क्त्वा प्रत्ययस्य शुकः किञ्चित् निषेधं बाधित्वा स्वरति सूति सूयति धूयोदितो वा इति इड्विकल्पमाशङ्क्य आह स्वरत्यादेरिति मूले पश्यामः अधुना पुनः पश्यामः स्वरत्यादेः श्युकः किति इति नित्यम् इडभावं पूर्वविप्रतिषेधेन नित्यम् इडभावः पूर्वविप्रतिषेधेन नाम इटः अभावः भवति कथयति आर्धातुकस्य व्याख्यातरः कथयति आर्धातुकस्य इत्यादेः इडविधिकाण्डात् प्राग् नेड्वशीकृति इति इत्यादेः इणनिषेधकाण्डस्य आरम्भसामर्थ्यात् इह पूर्वविप्रतिषेधमाश्रित्य शुकः किति इति इणनिषेधः एव इति भावः पूर्वविप्रतिषेधाश्रयणञ्च लक्ष्यानुरोधे भवति तत्र विप्रतिषेधे परं कार्यमित्यत्र परशब्दस्य इष्टार्थवाचकतया सम्यक् इति अत्र भवति विशेषः सम्यक् अस्तु ततः अग्रे पश्यामः तर्हि श्रुत्वा सूत्वा धूत्वा नाम तदेव अत्र वाक्यं कर्तव्यं श्रुत्वा व्रजति सूत्वा पश्यति धूत्वा खादति इत्यादिकमपि समानकर्तव्योः पूर्वकाले इति सूत्रस्य सङ्गतिः यथा स्यात् तदर्थमत्र उदाहरणानि द्रष्टव्यानि निर्मातव्यानि इड्विकल्पविचारार्थं वस्तुतः विशेषेण अत्र स्वरत्यादयः इति केचन धातवः परिगणिताः पूर्वप्रतिषेधेन प्रकृते इण्निषेधः एव इति विशेषेण वक्तुम् अत्र इदम् उक्तम् समीचीनं ततः अग्रे पश्यामः अग्रे सूत्रं पश्यामः सूत्रं भवति त्वि स्कन्दिस्यन्दोः इति अस्ति षाष्ठमिदं सूत्रं भवति नलोपस्य निषेधविधायकमिदं सूत्रं भवति तत्र क्ति इति यथा विश्वपा इत्यस्य सप्तमीविभक्तेः एकवचनं विश्वपि इति भवति तद्वत् प्रकृते क्त्वा इत्येतस्य सप्तमीविभक्तेः एकवचनं क्त्वि इति भवति सप्तमीविभक्तेः एकवचनान्तं भवति स्कन्दिस्यन्दोः स्कन्दिश्च स्यन्द च स्कन्दिस्यन्दौ तयोः स्कन्दिस्यन्दोः एवम् अत्र विग्रहः ज्ञेयः ततः प्रकृते किं किम् अनुवर्तते कथयिष्यति व्याख्याता नलोपो नेति स्नान्नलोपः इत्यतः नलोप इति नाञ्चेः पूजायाम् इत्यतः नेति च अनुवर्तते इति भावः सूत्रार्थः द्रष्टव्यः त्वीति मूले एतयोः नाम कयोः स्कन्द इत्यस्य स्यन्द इत्येतस्य च धातोः नलोपः न स्यात् नलोपः न प्रवर्तते न लोपः न स्यात् क्त्वि परे नाम क्त्वा प्रत्ययः यदा परतः भवति इति भावः क्त्वा शब्दस्य सप्तमी एकवचनमस्तु ततः आतः इति योगविभागात् आल्लोपः इति कथयति
क्व क्त्वि इत्यत्र आतो धातोः इत्यत्र आतः इति योगविभागात् इति अयं विमर्शः पूर्वमूले एव कृतः वर्तते सन्धिप्रकरणे क्वचिदिति स्मर्यते। अस्तु, रूपं पश्यामः। स्कन्त्वा इत्यस्ति। स्कन्दिर धातोः रूपम् अनुदात्तोपदेशत्वान् नेट् एवं खलु। अनुदात्तोपदेशो वनितुनोत्यादिनामनुनासिकलोपो झलिङ् इति इत्यनेन अत्र नैव अनिदितां हलोपधायाः क्ङिति इत्यनेन सूत्रेण नकारलोपः प्राप्तः, तस्य क्तिस्कन्दिसिन्धोः इत्यनेन निषेधः कृतः। सम्यक्। स्यन्दुधातोः उक्त्वा प्रत्यये आह ऊदित्वा दिड्वा स्यन्त्वा स्यन्दित्वा केन स्वरति सूति सूयति धूयोदितो वा इत्यनेन सूत्रेण विकल्पेन इट् भवति। परन्तु नकारलोपः यः प्राप्तः भवति अनिदितां हलोपधायाः क्ङिति इत्यनेन सः तु अत्र न प्रवर्तते इति भावः। इत्यस्ति। इदानीं त्वा प्रत्ययसम्बद्धा काचित् इतोपि व्यवस्था पठनीया वर्तते प्रथमाध्यायस्था। अतः त्वा सम्बद्धानि प्रथमाध्यायस्थानि कानिचन सूत्राणि अधुना अत्र अग्रे उच्यमानानि सन्ति। त्वा प्रत्ययविधायकानि तु इतोपि सूत्राणि पठनीयानि सन्ति, तानि अग्रे कदाचित् पठेरन्। परन्तु सद्यः तु आम्, अत्र त्वा क्वचित् सेट्कत्वं भजते, क्वचित् सः नाम कित् अस्ति चेदपि तस्य अकिदत्वं विशेषेण प्रयोजनेन उच्यते। अतः तदधुना पठनीयं वर्तते। भवतु। तत्र मूले व्याख्यायाञ्च सूत्रं दृश्यते नक्त्वा सेट् इति। तत्र व्याख्यायां न वक्त्वा इति जातमस्ति, तत्र वकारः इति यः जातः वर्तते सः ततः वारणीयः। नक्त्वा सेट् इत्येव वर्तते। समीचीनं। तत्र न इति अव्ययपदं भवति। क्त्वा इति तु तत्र प्रथमान्तं पदं भवति। सेट् इति अपि प्रथमान्तं भवति। इटा सह सेट् सः स्थाने स इति आदेशः भवति। वोपसर्जनस्य इति द्रष्टव्यम्। आम्, किन्नेति कथयति असंयोगा लिट् इत्यतः किदित्यनुवृत्तेरिति भावः। कोऽर्थः मूले पश्यन्तु। सेट् क्त्वा किन्न स्यात्, कित् न भवति इति भावः। शीङ् शयनार्थकः धातुः, शीङ् शये, तस्मात् क्त्वा प्रत्ययः भवति। शयित्वा पठति नाम समानकर्तृकयोः पूर्वकाले इति क्त्वा प्रत्ययः। तस्मिन् त्वा प्रत्यये परतः तत्र इडागमः भवति आर्धातुकस्य इडबलादेः इत्यनेन। इदानीम् एषः सेट् क्त्वा कित् सन्नपि अकित् सम्पाद्यते। अकित् भवति अयं किन्न भवति। किन्न भवति इति कृत्वा तत्र धातोः ङीति च इति गुणस्य निषेधः यः प्राप्यमाणः भवति सः निषेधः न भवति। यतः इदानीम् अस्य कित्वं तु नास्ति, अकित्वम् अस्ति। कित्वं नास्ति इति कृत्वा अधुना प्रकृते तत्र गुणः भवितुम् अर्हति। अतः शे इत्वा अयादेशः शय्य इत्वा शयित्वा इति भवति। तदेव व्याख्यातः कथयन् अस्ति कित्वा भावान्न गुणनिषेधः इति। नाम गुणः प्रवर्तते एव इति भावः। ततः कथयति सेट् किं कृत्वा
अत्र तु क्त्वा प्रत्ययस्य नाम कृ धातोः अनिट्कत्वात् क्त्वा प्रत्ययस्य इडागमः न भवति इति कृत्वा अनिट् भवति एषः क्त्वा इति कृत्वा तस्य इडागमः एव न भवति। इडागमः यदि न भवति तर्हि अयं क्त्वा सेट् न भवति, सेट् न भवति इति कृत्वा नक्त्वा सेट् इत्यनेन सूत्रेण तत्र अकित्वमपि कर्तुं न शक्यते। अकित्वं नास्ति चेत् तस्य कित्वमेव अस्ति, कित्वमस्ति चेत् तर्हि गुणः अपि निषिध्यते, गुणः न भवति इति भावः। समीचीनं। ततः अग्रे सूत्रं पश्यामः। मृड मृद इति व्याख्याता इङ्गितं करोति। मूले पश्यामश्चेत् मृड मृद गुध कुशक्लिश वदवसः क्त्वा इति भवति सूत्रं। तत्र मृड मृद गुध कुशक्लिश वदवसः इति पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तं भवति। समाहारद्वन्द्वः अत्र मृडादीनां भवति। मृड मृद गुध कुश क्लिश वद वस एते सप्तधातवः अत्र परिगणिताः वर्तन्ते। सम्यक्। इदं सप्तमं सूत्रं वर्तते तत्रैव द्वितीये पादे। प्राक्तनं तु अष्टादशं सूत्रं पठितम्। नक्त्वा सेट् इति निषेधस्यापवादः इत्युच्यते। तर्हि कोऽर्थः मूले पश्यन्तु। एभ्यः सेट् क्त्वा कित् सेट् क्त्वा यः वर्तते सः कित् भवति एभ्यः। अतः सः तु आदौ एव कित् अस्ति, तस्य कित्वसम्पादनेन किम् इति न चिन्तनीयं। यतः नक्त्वा सेट् इत्येतस्य अयमपवादः भवति मृडादीनां धातूनां विषये। सम्यक्। अथवा मृडादिभ्यः धातुभ्यः क्त्वा प्रत्ययः परतः भवति, तदा नक्त्वा सेट् इति निषेधः न प्रवर्तते विशेषविधानसामर्थ्यात्। सः अकिन्न परन्तु किदेव भवति इति भावः। सम्यक्। मृडित्वा व्याख्यातः कित्वान् लघुपदगुणः खलु। अतः मृड् त्वा इडागमः मृडित्वा समानकृतयोः पूर्वकाले इति क्त्वा प्रत्ययः द्रष्टव्यः। मृदित्वा इत्याद्यप्युदाहार्यं मृदित्वा गुधित्वा कुशित्वा नवः मृदधातुः मृदित्वा गुधधातुः गुधरोषे गुधित्वा। ततः अग्रे धातुः वर्तते कुश इति अस्ति खलु। तर्हि तस्य कुशित्वा इति भवेत् खलु। अग्रे कथयति क्लिश इति मूले क्लिशधातुः अस्ति खलु अग्रिमः सूत्रे। क्लिशक्त्वा इति वेट्। कथं सूत्रं भवति? क्लिशक्त्वा निष्ठयोः इत्यनेन सूत्रेण विकल्पेन इडागमः भवति। सम्यक्। अतः क्लिशित्वा क्लिष्ट्वा इति रूपद्वयं भवति। यद् मूले दत्तमस्ति क्लिशित्वा, तत् किशित्वा इति जातमस्ति, तत्र लकारः अपि योजनीयः। एवं खलु। लेखनदोषः जातः अस्ति, टङ्कणदोषः। क्लिशित्वा क्लिष्ट्वा। व्याख्याता कथयति क्लिशहिंसायां दिवादौ ततः क्त्वा प्रत्ययस्य क्लिशक्त्वा निष्ठयोः इति वेड् इत्यर्थः। क्लिशो विवाधने इत्यस्य तु ऊदित्वाद् वेड् इति। सम्यक्। अतः एवं रूपद्वयं भवति। इड्वा भवतु अनिड्वा भवतु, क्त्वा तु किदेव भवति। अतः लघुपदगुणः वा लघुपदगुणः अत्र न भवति इति भावः। सम्यक्। क्लिशधातोः अनन्तरं वदधातुः वर्तते। तस्य रूपं दत्तमस्ति मूले उदित्वा। कथयति व्याख्याता वदधातोः क्त्वा प्रत्ययः वचिष्वपि इति सम्प्रसारणं, वचिष्वपि जादिनाङ्किति इति सम्प्रसारणाच्च पूर्वरूपादिकमिति भवति। उषित्वा अन्तिमः वसधातुः वर्तते। कथयति वसधातोः क्त्वा वसिकृधोः इति इट् सम्प्रसारणं। सम्यक्। सम्प्रसारणं च वचिष्वपि जादिनाङ्किति इत्यनेन एव। सम्यक् इत्यस्ति। अपि च कथयति शासिवसि इति शः, शासिवसि घसीनाञ्च इत्यनेन तत्र षत्वं च भवति। उषित्वा इति सिद्ध्यति।
पूर्वं सन्नन्तप्रकरणे पठितं सूत्रं स्मारयति रुदविद इति कित्वं रुदविदमोषगर्हिसोऽपि पृच्छस्संश्च इति सूत्रं पठितमासीत् खलु। तत्र सनः प्रसङ्गे दृष्टः किद्वद्भावः प्रकृते तु क्त्वा प्रत्ययपक्षे वर्तते एवं खलु। कः तस्य सूत्रार्थः नाम रुदादयः ये सन्ति तेभ्यः परतः सन् अथवा क्त्वा यः भवति तस्य कित्वं भवति तदेव कथयति व्याख्याता न क्त्वा सेट् इति निषेधस्य अपवादिति भावः रुदित्वा विदित्वा मुषित्वा गृहीत्वा तत्रत्याः धातवः सनः प्रसङ्गे चर्चिताः अधुना क्त्वः प्रसङ्गे चर्चिताः। सम्यक् अग्रिमं सूत्रम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिरहरदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च उत्तरकृदन्तप्रकरणस्यास्य अस्माकं क्रमे एषः 18 पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।